శ్రీ గురుభ్యో నమః. శ్రీ శివసహస్రనామ స్తోత్రం 51వ శ్లోకం నుండి 55వ శ్లోకం వరకు నేర్చుకుందాం. 51వ శ్లోకం. బహుప్రసాద बहुप्रसादः సుస్వప్నో सुस्वप्नो దర్పణోధ दर्पणोध త్వమిత్రజిత్ त्वमित्रजित् వేదకారో वेदकारो మంత్రకారో मन्त्रकारो విద్వాన్ विद्वान् సమరమర్దనః. समरमर्दनः। బహుప్రసాదः సుస్వప్నో बहुप्रसादः सुस्वप्नो దర్పణోధ త్వమిత్రజిత్ दर्पणोध त्वमित्रजित् వేదకారో మంత్రకారో वेदकारो मन्त्रकारो విద్వాన్ సమరమర్దనః. विद्वान् समरमर्दनः। బహుప్రసాదः సుస్వప్నో దర్పణోధ త్వమిత్రజిత్ बहुप्रसादः सुस्वप्नो दर्पणोध त्वमित्रजित् వేదకారో మంత్రకారో విద్వాన్ సమరమర్దనః. वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। बहुप्रसादः सुस्वप्नो दर्पणोध త్వమిత్రజిత్ వేదకారో మంత్రకారో విద్వాన్ సమరమర్దనః. 52వ శ్లోకం. మహామేఘ నివాసీ చ महामेघनिवासी च మహాఘోరో महाघोरो వశీకరః वशीकरः అగ్నిజ్వాలో अग्निज्वालो మహాజ్వాలో महाज्वालो అతిధూమ్రో अतिधूम्रो హుతో హవిః. हुतो हविः। మహామేఘ నివాసీ చ महामेघनिवासी च మహాఘోరో వశీకరః महाघोरो वशीकरः అగ్నిజ్వాలో మహాజ్వాలో अग्निज्वालो महाज्वालो అతిధూమ్రో హుతో హవిః. अतिधूम्रो हुतो हविः। మహామేఘ నివాసీ చ మహాఘోరో వశీకరః महामेघनिवासी च महाघोरो वशीकरः అగ్నిజ్వాలో మహాజ్వాలో అతిధూమ్రో హుతో హవిః. अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः। మహామేఘ నివాసీ చ మహాఘోరో వశీకరః అగ్నిజ్వాలో మహాజ్వాలో అతిధూమ్రో హుతో హవిః. 53వ శ్లోకం. వృషణ वृषणः శంకరో शङ्करो నిత్యవర్చస్వీ नित्यवर्चस्वी ధూమకేతనః धूमकेतनः నీలస్తథాంగ नीलस्तथाङ्ग లుబ్ధశ్చ लुब्धश्च శోభనో शोभनो నిరవగ్రహః. निरवग्रहः। వృషణः శంకరో वृषणः शङ्करो నిత్యవర్చస్వీ नित्यवर्चस्वी ధూమకేతనः धूमकेतनः నీలస్తథాంగలుబ్ధశ్చ नीलस्तथाङ्गलुब्धश्च శోభనో నిరవగ్రహः. शोभनो निरवग्रहः। వృషణः శంకరో నిత్యవర్చస్వీ ధూమకేతనः वृषणः शङ्करो नित्यवर्चस्वी धूमकेतनः నీలస్తథాంగలుబ్ధశ్చ శోభనో నిరవగ్రహः. नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः। వృషణः శంకరో నిత్యవర్చస్వీ ధూమకేతనः నీలస్తథాంగలుబ్ధశ్చ శోభనో నిరవగ్రహः. 54వ శ్లోకం. స్వస్తిదః स्वस्तिदः స్వస్తి భావశ్చ स्वस्तिभावश्च భాగీ भागी భాగకరో भागकरो లఘుః लघुः ఉత్సంగశ్చ उत्सङ्गश्च మహాంగశ్చ महाङ्गश्च మహాగర్భ महागर्भ పరాయణః. परायणः। स्वस्तिदः स्वस्तिभावश्च। स्वस्तितः स्वस्तिभावश्च भागी भागकरो लघुः भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः महागर्भपरायणः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः स्वस्तितः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः. 55వ శ్లోకం. కృష్ణవర్ణ कृष्णवर्णः సువర్ణశ్చ सुवर्णश्च ఇంద్రియం इन्द्रियं సర్వదేహినాం सर्वदेहिनां మహాపాదో महापादो మహాహస్తో महाहस्तो మహాకాయో महाकायो మహాయసాః. महायसाः. కృష్ణవర్ణः సువర్ణశ్చ कृष्णवर्णः सुवर्णश्च ఇంద్రియం సర్వదేహినాం इन्द्रियं सर्वदेहिनां మహాపాదో మహాహస్తో महापादो महाहस्तो మహాకాయో మహాయసాః. महाकायो महायसाः. కృష్ణవర్ణः సువర్ణశ్చ ఇంద్రియం సర్వదేహినాం कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां మహాపాదో మహాహస్తో మహాకాయో మహాయసాః. महापादो महाहस्तो महाकायो महायसाः. కృష్ణవర్ణः సువర్ణశ్చ ఇంద్రియం సర్వదేహినాం మహాపాదో మహాహస్తో మహాకాయో మహాయసాః.